अथ 34 सर्गः। कृतोद्वाहे गते तस्मिन् ब्रह्मदत्ते च राघव अपुत्रः पुत्रलाभाय पौत्रीमिष्टिमकल्पयत्। इष्ट्याम् तु वर्तमानायाम् कुशनाभम् महीपतिम् उवाच परमोदारः कुशो ब्रह्मसुतस्तदा पुत्रस्ते सदृशः पुत्र भविष्यति सुधार्मिकः गाधिम् प्राप्स्यसि तेन त्वम् कीर्तिम् लोके च शाश्वती। एवमुक्त्वा कुशो नाम कुशनाभम् महीपतिम् जगामाकाशमाविश्य ब्रह्मलोकम् सनातनम्। कस्यचित्वथ कालस्य कुशनाभस्य धीमतः यज्ञे परमधर्मिष्ठो गाधिरित्येव नामतः। स पिता मम काकुत्स्थगाधिः परमधार्मिकः कुशवंशप्रसूतोऽस्मि कौशिको रघुनन्दन। पूर्वजा भगिनी चापि मम राघवसुव्रता नाम्ना सत्यवती नाम ऋचीके प्रतिपादिता। सशरीरागता स्वर्गम् भर्तारमनुवर्तिनी कौशिका परमोदारा प्रवृत्ता च महानदी। दिव्या पुण्योदका रम्या हिमवन्तमुपाश्रिता लोकस्य हितकार्यार्थम् प्रवृत्ता भगिनी मम। ततोऽहम् हिमवत्पार्श्वे वसामि नियतः सुखम् भगिन्याम् स्नेहसंयुक्तः कौशिक्याम् रघुनन्दन। सा तु सत्यवती पुण्या सत्ये धर्मे प्रतिष्ठिता पतिव्रता महाभागा कौशिकी सरिताम्बरा। अहम् हि नियमाद्राम हित्वा ताम् समुपागतः सिद्धाश्रममनुप्राप्तः सिद्धोऽस्मि तव तेजसा। एषा राम ममोत्पत्तिः स्वस्य वंशस्य कीर्तिता देशस्य हि महाबाहो यन्माम् त्वम् परिपृच्छसि। गतोऽर्धरात्रः काकुत्स्थकथाः कथयतो मम निद्रामभ्येहि भद्रन्ते मा भूद्विघ्नोध्वनीहनः। निष्पन्दास्तरवः सर्वे निलीना मृगपक्षिणः नैषेन तमसा व्याप्ता दिशश्च रघुनन्दन। शनैर्विसर्ज्यते सन्ध्या नभो नेत्रैरिवावृतम् नक्षत्रतारागहनम् ज्योतिर्भिरवभासते। उत्तिष्ठते च शीतांशुः शशीलोकतमोऽनुदः ह्लादयन् प्राणिनाम् लोके मनांसि प्रभया स्वया। नैषानि सर्वभूतानि प्रचरन्ति ततस्ततः यक्षराक्षससङ्घाश्च रौद्राश्च पिशिताशनाः। एवमुक्त्वा महातेजा विरराम महामुनिः साधु साध्विति ते सर्वे मुनयो ह्यभ्यपूजयन्। कुशिकानामयम् वंशो महान् धर्मपरः सदा ब्रह्मोपमा महात्मानः कुशवंश्या नरोत्तमाः। विशेषेण भवानेव विश्वामित्रमहायशः कौशिकी सरिताम् श्रेष्ठा कुलोद्योतकरी तव। मुदितैर्मुनिशार्दूलैः प्रशस्तः कुशिकात्मजः निद्रामुपागमच्छ्रीमानस्तम् गत इवांशुमान्। रामोऽपि सह सौमित्रिः किञ्चिदागतविस्मयः प्रशस्य मुनिशार्दूलम् निद्राम् समुपसेवते। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 34 सर्गः।